लंबोदराय गणन्ताय उग्रविनाशने वरदमूर्तये नमः। ओम गणेशदेवतायै नमः। ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो गणाधिपः प्रचोदयात्। ओम गणपतये नमः। भद्रं कर्णेभिर्देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तच्छ्वागुंसस्तनोभिः येषेमदेवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नस्तार्योरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ स्थिरैरङ्गैस्तच्छ्वागुंसस्तनोभिः येषेमदेवहितं यदायुः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपाद सभाविं विश्वदावृत्वा दशाङ्गुलम् पुरुष एवेदं सर्वम् यद्भूतं यच्च भव्यम् उताम्रोत तस्य शानः यदन्नेनातिरोहति एतावानस्य महिमा अतोऽध्यायागस्य पुरुषः पादोऽस्येह भवत्रः ततो विश्वं चक्रामत शासनानशनाभे तस्माद्विराडजायत विराजोऽधिपुरुषः स जातोऽत्यविश्वदा पश्याद्भूमतोऽपरः यत्पुरुषेण हर्षा देवा यज्ञमतन्वता वसन्तोऽस्यासीदाद्यं ग्रीष्मयुग्मशरद्रविः सप्तास्यासन् परिदयः त्रिसप्तसमिधः कृताः देवायुर्यज्ञं तन्वानाः अवज्ञं पुरोषं पशो तयज्ञं बर्हिष्य प्रोक्षन्नः पुरोषं जातमकृतः तेन देवाय दन्ता साध्यार्षस्वे तस्मात् जाता जावयः यत्पुरुषं जगतः कातेधाव्यः कल्पयन्ना मुखं किमस्य कौ बाहो कावूरो पादावच्छेदे ब्राह्मणो सिंहमासीत् बाहो राजन्यकृतः पूर्वोदरस्य द्वैस्यः पद्भ्यागं शूद्रो जायत चन्द्रमा मनसो जातः चक्षुःसूर्यो जायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुर्जायत नाभ्यासेन्दरिक्षं शेषोद्यौ समावर्तत पद्भ्यां भूमृतिशस्त्रोत्रात् तथा लोकागमकल्पयन्ना वेदाहमेतं पुरोषं महान्तम् आदित्यवर्णं तमास्तमाने सर्वाणि रूपाणि विचित्रिणः नामानि वित्वा धोमयदासे माताप्रस्ताद्यमोदाधारा शक्नस्य विद्वान् प्रविष्टः तमेवं विद्वान् विदहवते नान्यः परमाश्रयेनाय प्रजापतिस्तेभ्यन्तः अजायमानो बहुधा विजायते तस्य धीरः